Subscribe to Avadhana Saraswati Peetham YouTube channel. Like and share this video. ఇందాకనే నాగఫణ్ శర్మ గారు తెలియజేసినట్టుగా ఈ కావ్యానికి ఉండేటువంటి ప్రశస్తి అనేకమైనటువంటి అనుమానాల్ని తీర్చి వారికి చేదోడు వాదోడుగా ఉన్నటువంటి ఆచార్య రాణి సదాశివమూర్తి గారిని ఈ సందర్భంగా ప్రసంగించవలసిందిగా కోరుతున్నాను. ఓం శ్రీ మహాగణాధిపతయే నమః. ఓం శ్రీమాత్రే నమః. ఓం శ్రీ గురుభ్యో నమః. రత్నాకరధౌతపదాం హిమాలయ కిరీటినీ బ్రహ్మరాజర్షి రత్నాఢ్యాం వందే భారతమాతరం. వందే భారతమాతరం. వందే భారతమాతరం. సభా సరస్వత్యై నమః. పరమ పూజనీయాः మాన్యమాన్యాः భారత రాష్ట్ర వర్తమాన అధినాయక ముఖ్యాः హిందూ రాష్ట్ర పునర్నిర్మాణ వ్రతినః హైందవ భవిష్యత్ దార్శనికాः రాష్ట్రీయ స్వయం సేవక సంఘస్య అఖిల భారత సరసంఘచాలక ప్రవరాः అస్మాకం సర్వేషామపి అత్యంతం ప్రియతమాः ఆచార్య మోహన భగవత్వర్యాः తేభ్యः అస్మిన్ కళ్యాణ శుభావసరే అత్ర విశ్వభారత మహాకావ్య ఆవిష్కరణోత్సవः इति यः सन्दर्भः अस्ति स एव कल्याणशुभावसरः. अस्मिन् शुभावसरे तेषां कृते सविनयप्रणामाञ्जलिः. तथैव यद्यपि अस्माकं मध्ये न सन्ति तथापि तत्र अन्तर्जालमाध्यमेन अस्माकं कृते शुभसन्देशं दत्तवन्तः. तथैव आत्मीयसंस्कृतबन्धुभ्यः आसुकविता चक्रवर्तिभ्यः तत्र विशिष्य समग्रसंस्कृतविश्वस्य प्रेरणदातारः वर्तन्ते महामहोपाध्यायाः राष्ट्रपतिबिरुदपुरस्कारभाजः शताधिकपुरस्कारभाजः सत्यव्रतशास्त्रिणः तेषामपि अत्र अस्मिन् शुभकल्याणावसरे शुभाशंसनानि तैः प्रेषितानि तेभ्यः. तथैव अस्माकं प्रियतमसंस्कृतबन्धुभ्यः आसुकविता चक्रवर्ती वरेण्येभ्यः संस्कृतलोकमध्यमणिसदृशेभ्यः आचार्य रमाकान्तशुक्लवर्येभ्यः तेभ्यः अपि प्रणामाञ्जलिः. एवमेव अद्यतन विश्वभारतमहाकाव्यसन्तानकल्पकजन्मदातृभ्यः सहस्रधारा सुसंस्कृतान्ध्रकवितोद्गम समर्थेभ्यः प्रियतमेभ्यः आचार्य श्री माडुगुल नागपणिसर्व महाभागेभ्यः सभायाम् अन्तर्जाले च विराजमानेभ्यः सहृदय सार्वभौमेभ्यः सभायाम् अधस्तादपि पुरस्तादपि विराजमानेभ्यः सरस्वतीमूर्तिभ्यः सर्वेभ्यः अपि विनीतप्रणामाञ्जलिः समर्प्यते. इदानीम् अत्र कानिचन लघुवाक्यानि. विशिष्य रामसेतुनिर्माणे चिक्रोडस्यापि कश्चन अवकाशः वर्तते. चिक्रोडसेतुबन्धनन्यायः इति. सत्सु नैकेषु सरस्वतीमूर्तिषु सभायां सत्सु विश्वे बहुत्र एतेषां प्रणयिनः तथैव संस्कृत अनुरागिणः संस्कृत आन्ध्रभाषासु तत्र पण्डितवरेण्याः ये वर्तन्ते तेषु सत्सु अयं चिक्रोडः चितः अत्र द्वित्रिवाक्यानि समर्पयितुम्
महान् आनन्दविषयः। वस्तुतः अद्य पुण्यदिनम्, अद्य कल्याणदिनं, राष्ट्रकाव्यमिदं तत्र अस्माकं विश्वभारतीमिति नाम्ना यत् भाति अस्माकं सर्वेषां पुरतः चिरात् अचिरादेव भवतां सर्वेषां करकमलानि यदलङ्करोति तत् काव्यं यत् वर्तते विश्वभारतीमिति तत् राष्ट्रकाव्यमिति वक्तुं संशयः नास्त्येव। राष्ट्रकार्यमिदमपि विश्वभारतं विश्वस्य भायां रतमिदम्, अतः तत्र विश्वभारतम् इति। सर्वदा सततं देशोऽयं विश्वभारतं, तथैव कार्यम् इदमपि काव्यम् इदमपि विश्वभारतमेव। सामान्यतया काव्यस्य गुणवत्ता निरूपणार्थम् अंशत्रयं द्रष्टव्यं भवति। तत्र उत्तम मध्यम अधम काव्यभेदेन विद्यमानेषु काव्येषु कुत्र अन्तर्भवति इदं काव्यम् इति एकं। तथैव काव्यप्रतिभा कीदृशी अस्ति इति द्वितीयः अंशः। तथैव तृतीयः काव्यस्य प्रयोजनानि कानि इति। अत्र उत्तमोत्तमं काव्यम् इति पुण्यश्लोकस्य चरितम् उदाहर्तुमर्हति इति प्रतापरुद्रीय तत् कर्तुः विद्यानाथस्य वचनमनुसृत्य पुण्यश्लोकाः नैके सन्ति। राजानः सन्ति, महर्षयः सन्ति, ज्ञानिनः सन्ति, तपस्विनः सन्ति, योगिनः सन्ति, पतिव्रताः सन्ति, उत्तमोत्तमाः। यद्यपि बाल्ये एव प्राप्त अनुग्रहाः देवतानुग्रहाः वर्तन्ते अस्माकं भारते, तादृक् भारतस्य भारतमातुः वर्णनमेव अत्र विषयत्वेन वर्तते। भारतमाता भवति नायिका, धर्मपुरुषः भवति नायकः, अत्र रसः भवति शान्तरसः, शान्तरसः प्रकृतिरसः इति सर्वे रसाः शृङ्गारहास्य करुणरौद्रवीरभयानकभीभत्स अद्भुताः इति अष्टौ रसाः ये वर्तन्ते ते सर्वेपि विकृतिरसाः इति कथ्यन्ते आचार्यभरतेन। तादृक् नवरसमय भारते शान्तरसं प्रधानीकृत्य महाभारतवत् भाति विश्वभारतम्। अतः तादृशस्य विश्वभारतस्य आविष्करणं नाम अस्माकं सर्वेषाम् अपि अन्तरङ्गस्य आविष्करणमेव। अतः एतस्मात् काव्यात् उत्तमोत्तमं काव्यं नान्यत् भवितुमर्हति इति अहं वदामि। अधुनातनकाले कतिचन मुक्तकानि लिखित्वा अहमपि संस्कृतकविः इति प्रकटयन्ति मादृशाः। केचन षट्कानि दशकान् तथैव श्लोकदशकानि लिखन्ति, शतकानि लिखन्ति, लिखित्वा अहमपि कविः इति प्रकटयन्ति। परन्तु एतादृशि सन्दर्भे एतैः महानुभावैः नानृषि कुरुते काव्यमिति एकवर्षस्य सार्धैकवर्षस्य तपः फलमिदम्। अतः एते ऋषिकल्पाः अस्माकं श्री माडुगुल नागफणिशर्मा महाभागाः अतस्तावत् ऋषिकल्पैः एतैः कृतमिदं महाकाव्यं नाम माहात्म्ययुक्तं काव्यम्, अतः महाकाव्यमिति वक्तुं शक्यते। अतः काव्यप्रतिभावशादपि काव्यस्य तत्र काव्यत्वं गुणवत्ता च निरूप्यते इति उक्तमादौ। अतः अत्र काव्यस्य प्रतिभा कीदृशी इति यदि वयं पश्यामः, तत्र प्रतिभा नवनवोन्मेषशालिनी प्रज्ञा इति कथ्यते आचार्यभट्टतौ तेन। तदुक्तक्रमेण सा प्रतिभा सहजा उत्पाद्या औपासिकी च इति त्रिधा वर्तते। तत्र सहजा प्रतिभा जन्मान्तरसंस्कार विशेषवशात् जाता, अतः तादृक् जन्मान्तरसंस्कारवशात् जातप्रतिभया विभूषिताः सन्ति अस्माकं नागफणिशर्माणः। तथैव औपासिकी प्रतिभा अपि वर्तते। नित्यसारस्वतोपासकाः नित्यसरस्वतीपादसमर्चकाश्च एते, अतः औपासिकी प्रतिभा अपि वर्तते। अतः प्रतिभावतां मुखात् निःसृतं यत् वर्तते तत् मन्त्रभूतविषयः एव भवति इति अवश्यं वक्तुं शक्यते। मननात्रायते इति मन्त्रः इति न, मन्त्रस्य अर्थः तन्त्रेषु वर्तते, साक्षात् देवतास्वरूपमेव मन्त्रः इति। अतस्तावत् तादृक् मन्त्रस्वरूप आविष्कारः कृतः तैः, अतः तथापि एतत्
इदानीं तृतीयविषयम् उक्त्वा अहं विरमामि। तत्र काव्यप्रयोजनानि कानि इति चेत् काव्यं यशसे अर्थकृते व्यवहारविदे शिवेतरक्षतये सज्जः परनिर्वृतये कान्तासंहिततया उपदेशयुजे इति आचार्य मम्मटेन साक्षात् सरस्वती अवतार रूपी इति कीर्त्यमानेन कथितः विषयः। तद्वत् काव्यं यशसे नाम न तु कवेः यशसे परन्तु भारतदेशस्य यशसे भारतदेशस्य प्रतिष्ठार्थं तथैव भारते विद्यमानानां सर्वेषां भारतीयानां यशसे इदं सोपानं भवेत् इति। अनन्तरम् अर्थकृते अतः अर्थसिद्धिर्नाम न तु केवलं धनसिद्धिः, तत्र अर्थः राज्यं विश्वे भारतराष्ट्रस्य समग्रस्यापि रक्षणार्थम् एकं स्तोत्रमावश्यकं। तत् स्तोत्रमेव एतत् विश्वभारतम्। अतः तथापि एवमेव शिवेतरक्षते सर्वाण्यपि अमङ्गलानि परिहृतानि भवन्ति एतस्य काव्यस्य नित्यपारायणेन इति वक्तुं तत्र मनागपि सन्देहं वयं प्राप्तुम् अर्हाः। एवमेव सद्यः परनिर्वृतये भारतमातुः कीर्तनं, भारतमातुः पुण्यचरिताः पुत्राः ये वर्तन्ते, राजन्याः षोडश महाराजाः, षट्चक्रवर्तिनः, मुनयः, सप्तर्षयः इत्यादयः ये वर्तन्ते तेषां कीर्तनं यत् वर्तते तत् कीर्तनेनापि अस्माकं सर्वेषामपि तत्र आनन्दः भवति, सज्जः परनिर्वृत्तिः भवति इति कारणात् सज्जः परनिर्वृतये इति कान्तासंहिततया उपदेशयुजे। कान्तासु लोकोत्तरकान्ता भवति भारतमाता, अतः तस्याः साक्षात् उपदेशरूपः अयं काव्यविशेषः प्रबन्धः इति। अतः अत्र वर्तन्ते साधारणतया विशेषः अत्र एकः अस्ति, कल्पः इति कथ्यते। कल्पः नाम लोके एको सुरलोके अपि एक एव कल्पवृक्षः वर्तते, परन्तु एतैः कल्पवृक्षवाटी निर्मिता अस्ति अत्र। अतः 18 कल्पैः गज वृषभ कल्पवृक्ष कामधेनु हंस पद्म मत्स्य तीर्थ कूर्म वराह अश्व मयूर भूकल्प क्षेत्र मृगेन्द्र जनेन्द्र नरेन्द्र भारतांबा कल्पैः भासमाना इयं कृतिः। अतः सर्वदा इयं कृतिः सर्वेषां तत्र प्रीतिं प्राप्नोतु, प्राप्नुयात् मान्यतां लोके, प्रापयेत् विश्वभावनां, भारतांबा समर्चेयं विदुषकृतिः। कवीन्द्रोऽयं बुधेन्द्रोऽयं माडुगुलवंशाम्बुधौ समुत्पन्नः पूर्णचन्द्रः नागफणिकविराट् सुधीः। विश्वभारतनिर्माता विश्वश्रेयो विधायकः भारतांबा प्रियात्मजः जयतात् ऋषिवंशजः जयतादृशिवंशजः इति उक्त्वा विरमामि विस्तरात्। मह्यम् इमं महत्तरम् अवकाशं दत्तवद्भ्यः आत्मीयेभ्यः तत्र माडुगुल नागफणिशर्मा महोदयेभ्यः सभायां विराजमानेभ्यः सर्वेभ्यः तथैव सभायां पुरतः अपि विराजमानेभ्यः सरस्वतीमूर्तिभ्यः प्रणम्य विरमामि। नमस्काराः। Subscribe to Avadhana Saraswati Peetham YouTube channel. Like and share this video.